भागे च महेश्वरम् नैमिषे देवदेवं च गयायां प्रपितामहम् कुरुक्षेत्रे विदुस्थाणुं प्रभासे शशिशेखरम् पुष्करे तु यजागन्धिं विश्वं विश्वेश्वरे तथा अट्टहासे महानादं महेन्द्रे च महाव्रतम् उज्जयिन्यां महाकालं मरुकोटे महोत्कटम् शङ्कुकर्णे महातेजं गोकर्णे च महाबलम् रुद्रकोट्यां महायोगं महालिङ्गं स्थलेश्वरे हर्षिते च तथा हर्षं वृषभं वृषभध्वजे केदारे चैव ईशानं शर्वं मध्यमकेश्वरे सुपर्णाक्षं सहस्राक्षे सुसूक्ष्मं कार्तिकेश्वरे भवं वस्त्रापथे देवि उग्रं कनकले तथा भद्रकर्णे शिवं चैव दण्डके दण्डिनं तथा ऊर्ध्वरे तं त्रिदण्डायां चण्डीशं कृमिजाङ्गले कृत्तिवासं तथैकाम्रे छागले एकपर्दिनं कालिञ्जरे नीलकण्ठं श्रीकण्ठं मण्डलेश्वरे विजयं चैव काश्मीरे जयन्तं मरुकेश्वरे हरिश्चन्द्रे हरं चैव पुरुषचन्द्रे च शङ्करम् जटिं वामेश्वरे विन्द्यात् सौम्यं वैकुक्कुटेश्वरे भूतेश्वरं भस्मगात्रे ओङ्कारे उमरकण्टकम् त्र्यम्बकं च त्रिसन्ध्यायां विरजायां त्रिलोचनम् दीप्तमरकेश्वरे ज्ञेयं नेपाले पशुपालकम् यमलिङ्गं च दुष्कर्णे कपाली करवीरके जागेश्वरे त्रिशूली च श्रीशैले त्रिपुरान्तकम् रोहणं तु अयोध्यायां पाताले हाटकेश्वरम् कारोहणेन कुलीशं देविकायाम् उमापतिम् भैरवे भैरवाकारं मरं पूर्वसागरे सप्तगोदावरे भीमं स्वयंभूर्निर्मलेश्वरे कर्णिकारे गणाध्यक्षं कैलासे तु गणाधिपम् गङ्गाद्वारे हिमस्थानं जललिङ्गे जलप्रियम् अनलं वाडवेग्ना च भीमं बदरिकाश्रमे श्रेष्ठे कोटीश्वरं चैव वाराहं विन्ध्यपर्वते हेमकूटे विरूपाक्षं भूर्भुवं गन्धमादने लिङ्गेश्वरे च वरदं लङ्कायां च नरान्तकम् अष्टषष्टिरियं देवी तवाख्याता विशेषतः पठतां शृण्वतां वापि सर्वपातकनाशिनी तस्मात् सर्वप्रयत्नेन कीर्तनीया विचक्षणैः कालत्रयेऽपि शुचिभिर्विशेषाक्षिविधीक्षितैः लिखितापि वरारोहे यस्येषा तिष्ठते गृहे न तत्र जायते दोषो भूतप्रेत
च सर्पाणां न चौराणां वरानने नान्येषां भुभुजादीनां कदाचिदपि कुत्रचित्